नमो भगवते वासुदेवाय। सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषातात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैश्चैरनभ्यर्थितानभिः अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं शक्रपाणि द्रुममभिलषति व्यर्थम् अर्तिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्ततिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुडं गण्डोदन्मकरापकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपडल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारक्तङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्गारि पङ्गेरुकां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तव आर्तिच्छिदं पठन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाकां चरन्तो ये वक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगतः सर्वाभिलषितन् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिजदे पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते दशकं 90 विष्णु महत्व स्थावनम् भृगुमुनिमोहिन्यम्बरीषादिवृत्तेषु अयि तव हि महत्त्वं सर्वशर्वादिचैत्रं स्थितमिह परमात्मन्निष्कलावागभिन्नं किमपि यदवबाधं तद्धि रूपं तवैव मूर्तित्रयेश्वर सदाशिव पञ्चगं यत् प्राहुपरात्मं वपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु स वैकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकदनुं तव विष्णुमाहुः दादुत्तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वम् अपि चास्ति तमो विकारच्चेष्टाधिगं च तव शङ्करनाम्नि मूर्तौ तं च मूर्तिं त्यतिगतं परपुरुषं त्वां सर्वात्मनाभिः खलु सर्वमयत्वहेतोः शंसन्त्युपासनविधौ तदपि सरस्वतस्सु त्वद्रूपमित्यद्धि दृढं बहुन्न प्रमाणम् श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपादी त्वन्निष्टमेव न हि नाम सहस्रकादी व्याख्यात् भवत्स्तुति परश्च गतिं गतोन्दे मूर्तित्रयादिगमुवाच च मन्त्रशास्त्रस्यादौ कलायुष सुषमं सकलेश्वरं त्वां ध्यानं च निष्कळमसौ प्रणवे खलु त्वामेव तत्र सकलं निजगादनान्यं समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक् सत्यपदत्रिभागदः परं पदं ते कथितं न शूलिनः यद्ब्राह्मकल्प इह भागवतद्वितीयस्कन्धोदितं वपुरनावृतमीशदात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधव शिवपरो विपुराणसारे ये स्वप्रकृत्यनुगुणाश गिरिशं भजन्ते तेषां फलं हृदयैव तदीयभक्त्या व्यासोहितेन कृतवान् अधिकारी हेतोः स्कन्धादिकेषु तव हानिवचोत्तवादैकीं भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेदार्थवादगदय खलु रोचनार्थाः स्कान्दादिकेषु भगवोऽत्र विरुद्धवादाः त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषोऽभिबुधो मयोक्तं तन्मन्त्रशास्त्रभजनाद्यभिदृष्टमेव व्यासोक्तिसारमय भागवतोपगीतक्लेशान् विधूय गुरु भक्तिपरं परात्मन् श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। थैंक यू।